अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। हरितक्रान्तेः जनकस्य एम.एस. स्वामीनाथनवर्यस्य जन्मशती अद्य प्रधानमन्त्री नरेन्द्र मोदी शताब्दीकस्य अन्ताराष्ट्रिय सम्मेलनस्य कुर्यात् शुभारम्भम्। सार्वकालिकक्रान्तिः जैवीय समृद्धेः मार्गः इत्येतयोः विषययोः भवेत् विचारः। प्रतिशतं 50% वाणिज्यिककरप्रवर्तनस्य ट्रम्प इत्येतस्य निर्णयः भारतेन प्रतिपादितः अकारणाविष्कृतः तर्कहीनः च। कथितम् आपणाधारितः अस्ति तैलायातनिर्णयः। राष्ट्रियहितानां रक्षायै तावत् उत्थापयिष्यन्ते आवश्यकाः पदक्रमाः। ट्रम्प इत्येतस्य प्रतिशतं 50% वाणिज्यिककरप्रवर्तनस्य निर्णयमालक्ष्य क्रुद्धः ब्राजीलदेशस्य राष्ट्रपतिः उक्तवान् ट्रम्प इत्येतेन समं संवादं समाचर्य नैव करिष्यति स्वीयम् अपमानम्। तावत् ब्रिक्स देशैः सममसौ करिष्यति करप्रवर्तनप्रकरणे चर्चाम्। संसदि नियमान् उद्धृत्य पक्षविपक्षयोः मध्ये बिहारराज्यस्य SIR इत्याख्ये प्रकरणे प्रवर्तमानः अस्ति गतिरोधः। उभयोः सदनयोः अद्य खेल सामुद्रिकव्यापारेण सम्बद्धेषु महत्त्वपूर्णेषु विधेयकेषु चर्चा प्रस्ताविता। अपि च आपत्समुद्धरणप्रयासे उत्तरकाशीस्थितः धारालीत्याख्यः ग्रामः केन्द्रराज्यप्रशासनयोः अभिकरणानां साहाय्येन युद्धस्तरे प्रवर्तमानम् आपदुद्धाराभियानम्। उत्तराखण्डराज्ये अद्य अपि अनेकेषु स्थलेषु अधिकवृष्टेः सम्भावना। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य एम.एस. स्वामीनाथनवर्यस्य जन्मशतीम् आलक्ष्य अन्ताराष्ट्रियसम्मेलनस्य उद्घाटनं कुर्यात्। त्रिदिवसीयः एषः कार्यक्रमः पूसा इत्यत्र स्थितया भारतीयकृष्यनुसन्धानपरिषदा आयोज्येत। अत्रावसरे प्रधानमन्त्री नरेन्द्र मोदी उपस्थितं जनसमूहमपि सम्बोधयेत्। सममेव असौ एम.एस. स्वामीनाथनवर्यस्य सम्माने प्रशासनद्वारा स्मारकं पणकं प्रैषपत्रमपि प्रकाशयेत्। एतस्य सम्मेलनस्य विषयः सार्वकालिकक्रान्तिः जैवीयसमृद्धेः मार्गः इति अस्ति। प्रधानमन्त्री नरेन्द्र मोदी ह्यः दिल्ल्याः कर्तव्यपथस्थितस्य तृतीयस्य कर्तव्यभवनस्य उद्घाटनं विहितवान्। एतस्य भवनस्य निर्माणोद्देश्यं प्रशासनिकप्रक्रियाणां सुव्यवस्थितीकरणं तत्र अधिककार्यकुशलता संवर्धनं च अस्ति। एतद्धि विनूतनं भवनं सम्पूर्णायामपि दिल्ल्यां प्रसृतानां विविधानां मन्त्रालयानां विभागानां च एकत्रीकरणेन सह दक्षताधिक्यस्य नवीनतासमानयनस्य सहयोगसंवर्धनस्य च उद्देश्यानि युगपदेव पूर्णयेत्। एतद्धि तृतीयं कर्तव्यभवनं सेण्ट्रल् विस्टा इत्यस्य समग्रस्य एव व्यापकनिर्माणपरायाः परियोजनायाः भागः अस्ति। भवनमेतत् प्रशासनस्य व्यापकप्रशासनिकपरिष्कारकार्यक्रमस्य प्रतीकभूतम्। तृतीयकर्तव्यभवनगतं निर्माणकार्यं पर्यावरणसन्धारणसापेक्षं सम्पादितम् अस्ति, यत्र निर्गमनविरहितापशिष्टप्रबन्धनम्, आन्तरिकघनापशिष्टप्रसंस्करणम् इत्यादीनि सौविध्यानि सन्निहितानि सन्ति। भवननिर्माणार्थं पुनर्नवीकरणस्वभावयुतानां निर्माणसामग्रीणाम् अपि अत्र बहुशः उपयोगः विहितः अस्ति। एतेन सह भवने ऊर्जादक्षतायाः जलप्रबन्धनस्य च विषये अपि प्रकृष्टम् अवधानं प्रदत्तमस्ति। प्रधानमन्त्री नरेन्द्र मोदी तावत् एतस्य भवननिर्माणस्य कार्यकर्तृभिः सह अपि संवादं विहितवान्। प्रधानमन्त्री भवनपरिसरे एतस्मिन् पादपारोपणम् अपि कृतवान्। ट्रम्प इत्येतस्य प्रतिशतं 50% वाणिज्यिककरप्रवर्तनस्य निर्णयः तावत् भारतेन अकारणाविष्कृतः तर्कहीनः च इत्येवं प्रतिपादितः। तावत् भारतीयविदेशमन्त्रालयेन कथितं यत् तैलायातनिर्णयः आपणाधारितः भवति, अथ च राष्ट्रियहितानां रक्षायै भारतेन आवश्यकाः पदक्रमाः तत्र उत्थापयिष्यन्ते। अपरत्र ट्रम्प इत्येतस्य प्रतिशतं 50% वाणिज्यिककरप्रवर्तनस्य निर्णयम् आलक्ष्य ब्राजीलदेशस्य राष्ट्रपतिः क्रुद्धः अस्ति। असौ उक्तवान् ट्रम्प इत्येतेन समं संवादं समाचर्य असौ स्वकम् अपमानं नैव कारयिष्यति। तावदसौ वाणिज्यिककरप्रवर्तनप्रकरणे
ब्रिक्स इत्येतस्य संघटनस्य देशैः समं चर्चामपि करिष्यति। संसदि नियमान् उद्धृत्य पक्षविपक्षयोः मध्ये बिहारराज्यस्य SIR इत्याख्ये प्रकरणे गतिरोधः प्रवर्तमानः अस्ति। तावत् प्रावृट्सत्रावधौ अद्य उभयोः सदनयोः खेलसामुद्रिकव्यापारेण सम्बद्धेषु महत्त्वपूर्णेषु विधेयकेषु चर्चा प्रस्ताविता अस्ति। मुख्यमंत्री पुष्कर सिंह धामी इत्यसौ धराली इत्याख्यग्रामस्य आपदादुष्प्रभावितक्षेत्राणां निरीक्षणं विधाय सहायता सम्बद्धानां कार्याणां तावत् विशेषतः समीक्षणं विहितवान्। मुख्यमंत्री क्षेत्रस्य प्राकृतिकापदया दुष्प्रभावितान् क्षेत्रगतान् जनान् मिलित्वा तेषां स्वास्थ्यादिविषये ज्ञातवान्। मुख्यमंत्री दुष्प्रभावितपरिवारेभ्यः सम्भावितानां सर्वविधसहायतानाम् आश्वासनं प्रदाय सम्बद्धायाः प्रगतेः समीक्षामपि कृतवान्। तावदसौ आपदास्थले एव नियोजितं साहाय्योद्धारकार्यक्रमेषु संलग्नं कर्मचारिवृन्दमपि मिलितवान्। तेन अधिकारिणः निर्दिष्टाः यत् साहाय्योद्धारसामग्र्यः सर्वेभ्यः दुष्प्रभावितेभ्यः यथासमयमेव प्राप्यन्ते इति। सेना के लोगों ने 190 के करीब लोगों को रेस्क्यू किया है। धराली के दाहिनी तरफ से लगभग 120 लोग और धराली के बाईं तरफ से 70 लोगों को रेस्क्यू किया गया है। उनको सुरक्षित स्थानों पर पहुंचाया गया है। अभी घायलों को भी जो है वहां से रेस्क्यू करके उत्तरकाशी लाया जा रहा है। कुछ को वहां एम्स में जो जरूरी है उनको हायर सेंटर रेफर किया जाएगा। मेघस्फोटेन धराली सम्बद्धे दुष्प्रभावितस्थले भारतीयसेना साहाय्यसमुद्धारकार्याणि तीव्रतया सम्पादयति। भारतीयसेनया द्रुततरं समन्वितं च मानवसाहाय्योद्धाराभियानम् आरब्धम् अस्ति। एतदन्तर्गतं पदातिसेनया सह अभयन्त्रिदलानां हि 25,200तः अपि अधिकाः सैन्यकर्मचारिणः अन्वेषणोद्धारादि कार्येषु संलग्नाः दृश्यन्ते। अभियाने एतस्मिन् अधिकगतिम् आनेतुं हर्षिल इत्यत्र सैन्यवायवीयस्थात्रमपि कार्यरतमस्ति। चिनुक MI-17 HAL इत्याख्यानि विशेषोदग्रयानानि जॉलीग्रांट, चंडीगढ़, सरसावा इत्येतेषु सैन्यवायवीयस्थात्रेषु सैनिकानां सामग्रीणां च वायवीयमार्गेण प्रापणार्थं सर्वथा तत्पराणि अवलोक्यन्ते। उत्तरकाशी स्थिते धराली क्षेत्रे दुरापन्नां भीषणापदाम् आलक्ष्य आपदा नियंत्रण प्रकोष्ठे मन्त्रणा अनुष्ठिता। मन्त्रणायाः अनन्तरम् आपदा सचिवः विनोदकुमार सुमनः उक्तवान् यत् येषु क्षेत्रेषु आपदायाः सम्भावना अस्ति तेभ्यः स्थलेभ्यः तावत् जनाः सुरक्षितस्थानेषु सम्प्रेषिताः सन्ति। दुष्प्रभावितेभ्यः जनेभ्यः निवासभोजनादयः व्यवस्थाः अपि प्रशासनपक्षतः विहिताः सन्ति। यावत् स्थितिः सामान्या नैव भवति तावत् प्रशासनपक्षतः एवमेव व्यवस्थोपपादनं करिष्यते। जॉलीग्रांट में कई हेलीकॉप्टर हमारे आर्मी के और हमारे सिविल के आ गए हैं। जो भी हेलीकॉप्टर यहाँ आ गए हैं सब उड़ने का प्रयास कर रहे हैं। विंडो का इंतजार है। ज्यों ही समय मिलेगा तत्काल वो मौके पर जाएंगे। जिनको हटाया गया है माननीय मुख्यमंत्री जी द्वारा सभी के लिए रहने खाने की व्यवस्था के लिए कहा गया है। अगर किसी के पास बिस्तर या कोई कपड़े की आवश्यकता है, कंबल वगैरह की आवश्यकता है, उसके लिए भी कहा गया है। और जब तक स्थिति सामान्य नहीं होती है तब तक प्रशासन उनकी व्यवस्था कराएगा। हमारी मैन पावर और मशीनें तैयार हैं। यहाँ पर तीनों हेलीकॉप्टर से एक बार में हम बहुत सारे लोगों को भेज सकते हैं, या JCB मशीन या कोई बड़ा कोई सामग्री है उसको हम भेज सकते हैं। और जितने भी आधुनिक उपकरण हो सकते हैं सभी प्रकार के उपकरणों का हम लोग प्रयोग कर रहे हैं। प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे देशेन गिनीज़ वर्ल्ड रेकॉर्ड इत्यत्र स्वनामाङ्कनं विधाय विशेषकीर्तिः आसादिता अस्ति। एषा हि विशिष्टा कीर्तिः परीक्षा पर चर्चा इत्येतस्मै कार्यक्रमाय भारतेन आप्तः। एतां सूचनां केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः सामाजिके सञ्जालपटले X इत्यत्र छायाचित्राणां माध्यमेन प्रकाशितवान्। स्वीय सन्देशे शिक्षामन्त्री प्रतिपादितवान् यत् प्रधानमन्त्रिणः मोदिनः नेतृत्वे परीक्षा पर चर्चा इत्येतस्य कार्यक्रमस्य विस्तारः प्रभावः च प्रतिवर्षं संवर्धमानः अस्ति। जगतः बृहत्तमनागरिकाभियानेषु एषः अभियानपरकः कार्यक्रमः परीक्षा सम्बद्धोद्विग्नतायाः न्यूनीकरणार्थं भावनात्मक स्वास्थ्यं व्यक्तिगतविकासं च संवर्धयितुमपि एकः अद्भुतः संवादः अस्ति। अवधेयं यत् परीक्षा पर चर्चा इत्येषः वार्षिकः कार्यक्रमः यस्य प्रथमं संस्करणं 18अधिक-2000तमे वर्षे आयोजितमासीत्, यद्धि प्रवर्तमानवर्षं यावत् अनुष्ठीयमानम्।
भारतमण्डपम् इत्यत्र गतदिने दिल्ली पुस्तकमेलकं समारब्धम्। दिल्ल्याः मुख्यमन्त्रिपदासीना रेखा गुप्ता एतस्य 19तमस्य दिल्ली पुस्तकमेलकस्य उद्घाटनं कृतवती। अत्र मुख्यमन्त्रिपदासीना रेखा गुप्ता उक्तवती यत् पुस्तकानि आजीवनं मित्राणि भवन्ति। सहैव असौ आङ्किकीये युगे अपि पुस्तकप्रेम आलक्ष्य तदनुरागिणः सर्वान् वर्धापितवती। हर व्यक्ति की साथी, हर व्यक्ति की दोस्त जो अकेले में भी आपका साथ निभाती है, कभी यादें बन करके, कभी सपने बन करके, कभी प्रेरणा बन करके और कभी लक्ष्य बन करके। किताबें वो मित्र हैं जो जीवन भर बिना किसी शर्त के, बिना किसी कंडीशन के आपके साथ रहती हैं। अवधेयास्पदमस्ति यत् भारतमण्डपम् इत्यत्र 12आख्ये भवने आगस्ट् मासस्य 10दिनाङ्कं यावत् आयोज्यमानस्य एतस्य पुस्तकमेलकस्य विषयः अस्ति पुस्तकानि अथ प्रकाशनं बहुभाषिकभारतस्य भविष्यम् इति। ऐषमः पुस्तकमेलके शुल्कमुक्तः प्रवेशः तावत् उद्घुष्टः अस्ति। गुजरात राज्यस्य संस्कृतमण्डलेन त्रिदिवसीयः संस्कृतसप्ताहमहोत्सवः ह्यः प्रभृते समारब्धः, यत्र संस्कृतगौरवयात्रा समायोजितं गता। एतस्मिन् संस्कृतसप्ताहमहोत्सवावधौ विविधाः शैक्षणिकाः, सांस्कृतिकाः, धार्मिकाः च कार्यक्रमाः आयोजयिष्यन्ते, येन संस्कृतभाषायाः महत्त्वेन युवानः परिचिताः अथ जागरूकाः अपि भवेयुः। वाराणसी स्थितेन इंदिरा गांधी राष्ट्रीय कला केन्द्रेण प्रोफेसर कमलेश दत्त त्रिपाठी इत्यस्य जन्मस्मृतिमुपलक्ष्य अचिरादेव स्मृतिव्याख्यानम् आयोजितम् अभवत्। व्याख्यानस्य विषयः आसीत् दक्षिणपूर्वेशियाक्षेत्रे संस्कृतमिति। कार्यक्रमे मुख्यवक्तृत्वेन सुप्रसिद्धः संस्कृतसाहित्यकारः प्रोफेसर हरिदत्त शर्मा उपस्थितः आसीत्। असौ व्यापकरूपेण दक्षिणपूर्वेशियाक्षेत्रे संस्कृतस्य प्रसारप्रभावयोः सर्वाङ्गीणायाम विषये स्वविचारान् प्रकाशितवान्, यत्र साहित्य, भाषाशास्त्र, रचना, विज्ञान, शिल्प, स्थापत्य, नाट्यादीनां विविधानां प्रसङ्गानां वर्णनं समाहितमासीत्। प्रशासनेन रचनात्मकस्वतन्त्रतां प्रति स्वीया प्रतिबद्धता पुनरुदीरिता अस्ति। एतदनु सूचनाप्रौद्योगिकी नियमस्य माध्यमेन OTT इत्येतेषाम् अध्यन्तर्जालपटलानां निरीक्षणार्थं त्रिस्तरीयं परिदेवनानिवारणतन्त्रं प्रवर्तितमस्ति। एतत् तन्त्रम् OTT इत्यध्यन्तर्जालपटले प्रकाशितानां सामग्रीणां विनियमितीकरणम् अथ अनुचितसामग्रीणां प्रसारणे प्रतिबन्धनम् आपादयिष्यति। सममेव प्रशासनेन स्पष्टं कथितं यत् प्रिंट, डिजिटल, AV इत्येतेषु माध्यमेषु प्राशासनिकसन्देशाः व्यापकदिशानिर्देशानुगुणं सञ्चालयिष्यन्ते। एतदर्थं प्रशासनेन वैश्विकप्रौद्योगिकीयक्षेत्रस्य महनीयैः समवायादिभिः समं सन्धेः अपि कृतः अस्ति। अथ AVGC XR इत्यत्र प्रशिक्षणार्थं भारतीय रचनात्मकप्रौद्योगिकी संस्थानस्य समारम्भः अपि जातः अस्ति। भारतस्य ऋतुविज्ञानविभागेन देशस्य अनेकस्थानेषु प्रचण्डवृष्टेः सञ्चेतना प्रकटिता अस्ति। ऋतुविज्ञानविभागस्य अनुसारेण उत्तराखण्डे, उत्तरप्रदेशे च अद्यत्वे अपि प्रचण्डवृष्टितः अत्यन्तं प्रचण्डा हि वृष्टिः जायेत। ततः एषा हि वृष्टिः न्यूनायेत। अथ आगामिषु 7 दिवसेषु पूर्वोत्तरदिग्वर्तिनि, पूर्ववर्तिदिग्भागीये च भारते प्रचण्डतः अत्यन्तं प्रचण्डवृष्टिः निरन्तरं भवितुं शक्नोति। एतस्मिन्नेव काले अरुणाचलप्रदेशस्य केषुचित् स्थानेषु ऑगस्ट मासस्य 8 दिनाङ्के अत्यन्तं प्रचण्डवृष्टिः सम्भवति। अपि च आगामिषु 7 दिवसेषु मध्यवर्तिभारते, राजस्थाने अपि न्यूनावृष्टिः सम्भाव्यते। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।